గోవింద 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 గోవింద. பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சதா फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा गोविंदा. ओम नमो श्री वेंकटेश प्रभुवर महिष्यै नमो नमः. శుభోదయం. శోభనమైనటువంటి శ్రీ శోభకృన్నామ సంవత్సరం ఉత్తరాయణం శిశిర ఋతు ఫాల్గుణమాసం కృష్ణపక్షం సప్తమి తిథిపూర్వకంగా సాగుతున్నటువంటి చక్కని అందమైనటువంటి సోమవారం నాడు అదిగో అంగరంగ వైభోగంగా అద్భుతమైనటువంటి సుఖపుర నిలయ తిరుచానూరు మహాసామ్రాజ్ఞి అమ్మ పద్మావతీదేవి తమ యొక్క నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని నిర్వహించుకునేటువంటి మంగళకరమైనటువంటి క్షణాలు. ఆకాశాధీశపుత్రీం శ్రితజన నివహాధీనచేత ప్రవృత్తిం వందే శ్రీ వెంకటేశ ప్రభువర మహిషీం దీనచిత్త ప్రతోషాం పుష్యత్పాదారవింద ప్రసుమర సుమహశ్యామిత స్వాశ్రితాంతతామిశ్రాం తత్వరూపాం సుఖపుర నిలయాం సర్వసౌభాగ్యదాత్రీం. అదిగో అంగరంగ వైభోగంగా పాలకడలిలో స్వయంగా చంద్రుడితో సమంగా ఆవిర్భవించినటువంటి దివ్యమూర్తి తాను ఇచ్చినటువంటి వరాన్ని అనుసరించి భగవంతుని యొక్క ఆదేశానుసారం స్వయంగా ఆకాశ మహారాజు యొక్క కుమార్తెగా జన్మించి ఆశ్రితులైనటువంటి సమస్తమైన ప్రాణుల యొక్క మనస్సులలో ఉన్నటువంటి సమస్త దోషాలను దూరం చేస్తూ వారిని కాపాడేటువంటి ఆ వెంకటేశ్వర ప్రభువర మహిషి అదిగో పద్మావతి మాత అద్భుతమైనటువంటి తన యొక్క పాదపద్మ ద్వంద్వాన్ని నిరంతరం భక్తితో నమస్కరిస్తున్నటువంటి వారి యొక్క హృదయాలలో ఉండే చీకట్లను సంపూర్తిగా తొలగించేటువంటి తత్వజ్ఞాన స్వరూపిణి స్వయంగా ఇక్కడ స్వామివారి యొక్క సంకల్పానుసారం మంత్రస్వరూపంతో మంత్రముగ్ధగా మంత్రనాయికగా మంత్రేశ్వరుడైనటువంటి ఆ భగవంతుని యొక్క ఆదేశానుసారం చక్కగా వికసించిన అనేక దళాలతో కూడినటువంటి తామర పుష్పంలోకి దిగివచ్చినటువంటి తామరస భావంతో నిరంతరం ఆనందాన్ని కలిగించేటువంటి దివ్యరూపిణి పద్మావతీ మాత సమస్తమైన సౌభాగ్యాలను అందించేటువంటి చక్కని స్వరూపంతో ఇదిగో ఇక్కడ
తాను ఆవిర్భవింపజేసినటువంటి మాతను చక్కగా ఆచరించడానికి, ఆదరించడానికి, ఆరాధించడానికి భగవానునిచే సంకల్పించబడిన పాంచరాత్ర ఆగమ విధానం. पवित्रेण सवेन च ब्रह्म पुनीमहे देवी पुनति देव्यागात् यामदन्तस्सधमाद्येषु वैश्वानरो रश्मिभिर्मा पुनादो पृथिवी सापयोभिः सवितस्त्रिभिः दक्षैः पुनाहिमान् नापो दिव्यङ्कसः दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे संभर्तकं रसं सर्वगुंसपूतमस्नादिदं मातरिश्वना संभर्तकं रसं क्षेरकं सर्पिर्मधोदकं स्वस्तिकि वयस्वतेः संभृतो रसः समृतकं हितं लोकमथो अमान् समर्थयन् पुनः देवैः समाभृताः स्वस्तिकि गतश्च्युतः संभृतो रसः ब्राह्मणे समृतकं हितं पवित्रेण आत्मानं पुनते सदा हस्तधारेण आवमान्यः पुनन्तु मायावत्यं पवित्रं दोद्यामगं हिरण्मयं ब्रह्मविदो वयं ब्रह्म पुनीमहे सुनीति सह मा पुनातो स्वस्त्यावरुणः समीच्या राजा अप्रमृणाभिः पुनातु मा तदवेदा मूर्जयन्त्या पुनातो भुवस्वः संयोरावृणीमहे यज्ञाय यज्ञपदये स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजास्तद्विपदे पुष्पदे ॐ शान्तिः शान्तिः शान्तिः. ॐ वारुणः वै क्रीतः उपनद्धगित्युपनद्धः मित्रः नः येति सुमित्राधः इति आहासान्ते इन्द्रस्य ऊरुं येति विशादक्षिणाम् इति आहादेवाः वै यं सोमम् अक्रीणन्नदम् इन्द्रस्य ऊरौ दक्षिणे येति साधगन् एषः खलु वै एतरिः इन्द्रः यजते स्मात् एवम् आहुरिति आयुषा स्वायुषेति सु आयुषा इति देवताः एव आरभ्य देवताः एव अन्वारभ्येत्यनु आरभ्य उदिति तिष्ठति उरो अन्तरिक्षम्
अन्वितिहीति आहान्तरिक्षदेवत्य इत्यन्तरिक्षदेवत्यः हि तर्हि सोमः आदित्याः सदः आदित्याः सदः येति सीता इति आहा यथा यजुर्ति यथा एव एतदेवीति वै येनं एतद् यद् वारुणं सन्तं मैत्रं करोति वारुण्यारुचा येति साधयति स्वया एव येनं देवतया वासुदा पर्यानक्यतीति परे आनक्यते सर्वदेवत्यमिति सर्वदेवत्यं वै वासः सर्वाभिः एव येनं देवताभिः समिति अथो इति रक्षसामपहच्च इत्यपहत्ते वनेषु वीति अन्तरिक्षं तथा इति आहवनेषु हि वीति अन्तरिक्षं तथा न वाजम् अर्वत्स्विचर्वतसो इति आहवाजं हि अर्वत्स्विचर्वतसोपयः अग्नियासो इति आहा अग्नियासो रस्विति हृदयसो इति आहा रस्विति हृदयसो हि कृतं वरुणः विक्षो अग्निं दिवि सूर्यम् इति आहा वरुणः हि विक्षो अग्निं दिवि सूर्यम् इति आहा दिविः सूर्यम् सोमम् अद्रो इति आहा रावणः वै अद्रयः तेषु वै एषः सोमम् दधाति यः यजते सात् एव आहा उदिति ऊर्यं जातवेदसमिति जाता वेदसम् इति सौर्या ऋचा कृष्णाजनमिति कृष्णाजन प्रत्यानक्यतीति प्रत्यानक्यते अक्षसाम् अपहत्या इत्यपहत्यै उस्रौ येति जितं धोरुषाः विधोः साहो इति आहा यथा यजुर्ति यथा यजोः एव एतद् प्रेति च वस्रा भुवः पते इति आहा भूतानां हि एषः पतिः विश्वानि अभीति धामानि इति आहा विश्वानि हि एषः अभीति धामानि प्रचवद इति प्राचवदे आत्माः परिपरीति परि विशते इति आहायते एव अधः सोमम् आक्रियमाणं गन्धर्वः विश्वावसुरिति विश्वा असुः पर्यमुष्णादिति परि अमुष्णाद् स्पहाते एव आहा अपरिमोषायेत परिमोषाय यजमानस्य स्वस्य यनीति स्वस्ति अयनी असि इति आहा यजमानस्य एव एषः यज्ञस्य अन्वारम्भ इत्यनो आरम्भः अनवच्छित्या इत्यनवच्छितिः वरुणः वै एषः यजमानम् अभियेति यते क्रीतः उपनद्धैत्युपनद्धः नमः मित्रस्य वरुणस्य चक्षुषे इति आहायेति सोमम् वहन्ति अग्निना प्रतीचे हेतौ सम्भवन्तः विजिसम्भवन्तौ यजमानम् अभिसमिति भवतः पुरा खलु वा एषः मेधाया आरम्भाणम् आरभ्येत्यारभ्य चरति यः दीक्षितः यत् अग्निषो बीजमित् अग्निषो बीजमित्यग्नि सोमेयं पशुम् आलभत इत्यालभते आत्मनिष्ठयन इत्यात्मनिष्ठयन एव अस्य सः तस्मात् तस्य न आस्यं पुरुषनिष्ठयन इति पुरुषनिष्ठयनः इव हि अधो इति खलु आहो अग्निशोमाभ्यामित्यग्नि सोमाभ्यां वै इन्द्रः वृत्रम् अहन्ने इति आहायते अग्निसोमीयमित्यग्नि सोमीयं पशुम् आलभत इत्यालभते वात्रघ्न इति वात्रघ्ना एव अस्य तस्मात् आस्यं वरुण्यारुचा परिति चरति स्वया एव येनं देवतया परिति चरति यद् उभौ विमुच्येति विमुच्य आतिथ्यं गृह्णीयात् यज्ञं विति छिन्द्यात् यद् उभौ अविमुच्येत्यविमुच्य यथा अनागताय जनागताय आतिथ्यं क्रियते तादृशे एव तत् विमुक्त इति विमुक्तः अन्यः अनड्वान् भवति अविमुक्त इत्यविमुक्तः अन्यः अथ आतिथ्यं गृह्णाति यज्ञस्य सन्दत्या इति सन्दत्ते
पत्नीः अन्वारभत इत्यनु आरभते पत्नीः पारेणक्यस्येति पारे ईशे पत्न्या एव अनुमतमित्यनुमतम् निरतीव पतीयते वै पत्नी यज्ञस्य करोति मिथुनां तदेव इति पत्न्याः एव एषः यज्ञस्य अन्वारम्भ इत्यनु आरम्भः अनवच्छित्य इत्यनवच्छित्यै यावद्भिरिति यावद्भिः वै राजा अनुचरैरित्यनुचरैः आगच्छति च आगच्छति सर्वेभ्यः वै तेभ्यः आदित्यं क्रियते छन्दागुंसि खलु वै सोमस्य राज्ञः अनुचराणि च नोचराणि अग्नेः आदित्यम् अशीष्णवे त्वा इति आह गायत्र्यै एव एतेन करोति सोमस्य आदित्यम् असि विष्णवे स्वाहा इति आह दृष्टुभे एव एतेन करोति हजितेः आदित्यम् असि विष्णवे स्वाहा इति आह जगत्यै एव एतेन करोति अग्नये स्वाहा रायस्पोषदावन्न इति रायस्पोषदावन्ने विष्णवे स्वाहा इति आह अनुष्टुभ इत्यनुष्टुभे एव एतेन करोति सेनाय स्वाहा सोमभद्र इति सोमभद्रे विष्णवे स्वाहा इति आह गायत्र्यै एव एतेन करोति पञ्चाक्षराः नाति पञ्चाक्षरे पञ्चाक्षराः पङ्क्तिः पाङ्गः यज्ञः यज्ञम् एव अवेति रुन्धे ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् गायत्र्यै वेदः आदित्यस्य क्रियते इति यत् एव अधः सोमं येति अहरत् तस्मात् गायत्र्यै उभयतः आदित्यस्य क्रियते पुरस्तात् परीक्षात् चाशिरः वै यते आदित्यं नवकपालैति नवकपालः पुरोडासः तस्मात् नवधेति नवधा शिरः विश्रुतमिति विश्रुतं नवकपालैति नवकपालः पुरोडासः भवति ते त्रयः कपाला इति त्रिकपाला ध्रुवकेति त्रिवृता स्तोमेन संमिता इति संमितः तेजः प्रवर्तते त्रिवर्ते तेजः एव यज्ञस्य ददाति नवकपाल इति नवकपालः पुरोडासः भवति ते त्रयः त्रिकपाला इति त्रिकपालाः त्रिवृतेति त्रिवृता प्राणेनेति प्राणेन संमिता इति संमिताः वै प्राण इति प्राणः श्रुतमिति त्रिवृतम् एव प्राणमिति प्राणम् अभिपूर्वमित्यभिपूर्वम् प्रजापतेः वै एतानि पक्षाणि यत् अश्ववाला इत्यश्ववालाः ऐक्षवी इति आश्ववाल इत्याश्ववालः प्रस्तर इति प्रस्तरः भवति ऐक्षवी इति गिरस्ति इति प्रजापतेरिति प्रजापतेः एव चक्षुः समिति भरति देवाः वै याः आहुतिरित्याहुतिः अजुहवहुताः असुराः निष्कामम् आदन्नेते देवाः कार्पर्यम् अवश्यन्ने कर्मण्यः वै कर्म येनेन कुर्वीत इति ते कार्मर्यमयानिति कार्मर्यमयाने परिधेनिति परिधेन अकुर्वत वै ते रक्षाकंसि अपेति कथायते कार्मर्यमया इति कार्मर्यमयाः परिधय इति परिधयः भवन्ति रक्षसाम् हत्या इत्यपहत्ति इति स्पर्शयति रक्षसाम् अन्वचाराजेत्यनवचाराय न पुरस्तात् परीति दधाति आदित्यः हि एव उच्यन्निच्यते जन् पुरस्तात् रक्षाकंसि अपहन्ति च वहन्ति ऊर्ध्वे इति समिधाविति संविधौ येति दधाति उपरिष्टात् एव रक्षाकंसि अपेति हन्ति यजुषा अन्यां तूष्णीम् अन्यां मिथुनत्वायेति मिथुनत्वाय द्वे इति येति दधाति द्विपादिति द्विपादे जमानः प्रतिष्ठित्य इति प्रतिष्ठित्ये ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति अग्निः च वै एतौ सोमः च कथा
सोमाय आदित्यां क्रियते न अग्नये इति यद् अग्नौ अग्निम् अधित्वा प्रहरतीति प्रहरति तेन एव अग्नये आदित्यां क्रियते अधो इति खलु आहुः अग्निः सर्वाः देवताः इति यद् हविः आसाद्येत्यासाद्य अग्नेम् मन्थति हव्याय एव आसन्नायेत्य सन्नाय सर्वाः देवताः जनयति असुरा इति देव असुराः संयत्ता इति संयत्ताः आसन् ते देवाः मिथा विप्रिया इति विप्रियाः आसन् ते अन्यः अन्यस्मै जैष्यायातिष्ठमानाः पञ्चधेति पञ्चाधा वीति अक्रावन् अग्निः वसुभिरिति वसुभिः सोमः रुद्रैः इन्द्रः मरुद्भिरिति मरुत् वरुणः आदित्यैः बृहस्पतिः विश्वैः देवैः ते अमन्यन्ता असुरेभ्यः वैदां भारुयेभ्यः यद् मिथा विप्रिया इति विप्रियाः स्मायाः प्रियाः तनुवः ताः समवद्यामः इति अवद्यामहे ताभ्यः ताः निरतिरुच्छायाः प्रथमः अन्यः अन्यस्मै दृष्ट्यात् इति तस्मात् शतानूनप्रिणां प्रथमः सः आत्म्यति ऋच्छति यत् दानूनप्रमिति दानो नत्रं समवद्यते इति अवद्यते भ्रातृव्या विभूत्या इति भ्रातृव्या अविभूत्यै भवति परेति अस्य भ्रातृव्यः भवति पञ्चकृत्वा अवेति यदि पञ्चधेति पञ्चधाहि ते ताः समवाद्यन्ते तेषाम् अवाद्यन्त अथो इति पञ्चाक्षरेति पञ्च अक्षराः पङ्क्तिः पाङ्गः यज्ञः यज्ञमेवावेति दुन्धेः आपदय इत्यापदयः त्वा गृह्णामि इति आह प्राण इति प्राणः वै आपदरित्यापतिः प्राणमिति प्राण एव प्रीणाति परिपदय इति परिपदय इति आह मनः वै परिपदिरिति परिपदिः मनः एव प्रीणाति तनो न प्रैति तनो न प्रेति आह तनुवाहि ते ताः समवाद्यन्ते दिशम् अवाद्यन्ता साक्वराय इति आह शक्यैः ते ताः समवाद्यन्ते दिशम् अवाद्यन्ता शक्पन्ने ओजिष्ठाय इति आह ओजिष्ठा हि ते तद् आत्मनः समवाद्यन्ते दिशम् अवाद्यन्ता अनाधृष्टमित्यनाधृष्टम् असि अनाधृष्यमित्यनाधृष्यम् इति आह अनाधृष्टमित्यनाधृष्टम् हि एतद् अनाधृष्यमित्यनाधृष्यम् देवानाम् ओजः इति आह देवानाम् हि एतद् ओजः इत्यभिषस्तिपाः नभिषस्तेऽन्यमित्यनभिषस्तेऽन्यम् इति आह अभिषस्तिपा इत्यभिषस्तिपाः हि एतद् अनभिषस्तेऽन्यमित्यनभिषस्तेऽन्यम् अन्विति मे दीक्षां दीक्षापतिरिति दीक्षापतिः मन्यताम् इति आह यथा यजरिति यथा यजो एव एतत् घृतं वै देवाः कृत्वा सोमम् अघ्नन्ने अन्तिकम् इव खलु वै एतत् चरन्ति यत् दानो न प्रेणेति दानो न प्रेण प्रचरन्तीति प्रचरन्ति अगुंसुरगुंसुरित्यगुंसुः अगुंसुः ते देवा सोमा शुच्या सोमायेति प्यायताम् इति ఓం నమో భగవత్యై దివ్యసుందరవిగ్రహాయై నమో నమః. చక్కని తల్లికి చాంగుబళ అంటూ అన్నమాచార్య స్వామి మెచ్చుకున్నట్లుగా అదిగో అంగరంగ వైభోగంగా ఆకాశంలో అలవోకగా తిరిగేటువంటి ఆ నక్షత్ర కన్యలకు నాయకుడైనటువంటి చంద్రుని యొక్క సోదరి
అద్భుతమైన రీతితో ఇక్కడ మంత్రముగ్ధగా మంత్రనాయికగా స్వామివారి చెంతన ఉంటూ తాను పద్మాసన పద్మముఖి పద్మనాభప్రియ అని విష్ణుపత్ని జగన్మాత విష్ణువక్షస్థలస్థితే విష్ణుదేవుని యొక్క వక్షస్థలంలోనే నివాసముంటూ జగన్మాతగా పద్మాసనగా పద్మహస్తగా అమ్మా మీకు నమస్సుమాంజలులు అంటూ చక్కగా కైంకర్యపరులు అమ్మవారిని సేవిస్తూ ఉండగా అదిగో ఆ తల్లి వధూవర పూజాత్మకమైనటువంటి లక్ష్మీనారాయణ పూజలో భాగంగా చక్కని పుష్పహార బంధం పరిమళభరితమైనటువంటి పుష్పాల చేత ఏర్పరచబడినటువంటి హారంతో అదిగో ఒకరినొకరు సంభావించుకుంటూ వేదమంత్రయుత ఓం ఏవా అస్యా అపవాగతే యతే మీయతే తత్ ఏవ అస్య ఏతేన ఏతి ప్యాయేతి ఏతి తుభ్యం ఇంద్రః ప్యాయతాం ఏతి త్వం ఇంద్రాయ ప్యాయస్వ ఇతి ఆహ ఉభౌ ఏవ ఇంద్రం చ సోమం చ ఏతి ప్యాయేతి ఏతి ప్యాయ సఖీన్ సంజ్ఞా మేధయా ఇతి ఆహ ప్రియః వై అస్య సఖాయః తాన్ ఏవ ఏతి ప్యాయేతి స్వస్తి దేహే దేవ సోమ అస్యాం అసియా इति आह आश्रमित्याश्रम एव एतां येति शास्त्रे प्रेति वै येते अस्मात् लोकात् क्षवन्ते ये सोमम् आप्याययन्तीत्याप्याययन्ति अन्तरिक्षदेवत्य इत्यन्तरिक्षदेवत्यः हि सोमः आप्यायत इत्याप्यायितः एष्टः राजः प्रेति इषे भगाय इति आहाजवा पृथिवीभ्यामित्या वा पृथिवीभ्याम् एव नमस्कृत्येति नमः कृत्य अस्मिन् लोके प्रतीति एवासुरा इति देव असुराः संयत्ता इति संयत्ताः आसन् ते देवाः बिभ्यतः अग्निं प्रेति अविसन् तस्मात् आहुः अग्निः सर्वाः देवताः इति ते अग्निम् एवावरोधं कृत्वा असुरान् अभीति अभवन् अग्निम् इव खलु वै एषः प्रेति विशति यः अवान्तरदीक्षामित्यवान्तरदीक्षाम् उपैतीत्युपायेति भ्रातृव्याभिभूत्या इति भ्रातृव्याभिभूत्यै भवति आत्मना प्रेति अस्य भ्रातृव्यः भवति आत्मानं एव दीक्षया पाति प्रजामिति प्राजाम् अवान्तरदीक्षयेत्यवान्तरदीक्ष अन्तरामिति सन्तरां मेखला समायच्छत इति सा आयच्छते प्रजेति प्राजा हि आत्मनः अन्तरतरेत्यन्तरातरा दत्तव्रत इति सप्तावृतः भवति मदन्ति भीमार्जयते निर्दिः अग्निः शीतेन वायति मिथ्याकृति संविद्धि जाते अग्नेः रुद्रिया तनोः इति याः स्वया आयेवायेन ते देवतया व्रतयति स्वयोनित्वाय शान्त्यै तेषाम् असुराणां तिस्रः पुरः आसन् अयस्मै अथ हरिणीताः देवाः देदं न अशक्नुवन् ताः उपसदेत्युपासदा एव अजिगीषन् तस्मात् आहूयः च एवं वेदायः च न उपसदे ुपासदा वै महापुरमिति महापुरं जयन्ति इति ते इषुं समिति अकुर्वत अग्निम् अनिकं सोमं शल्यं विष्णुं तेजनं ते अब्रुवन् कः इमाम् अशिष्यति इति रुद्रः इति अब्रुवन् रुद्रः वै क्रूरः सः अस्य तु इति सः अब्रवीत् वरं वृणैः अहम् एव पशूनाम् अधिपतिरित्यधिपतिः असामि इति स्माहते रुद्रः पशूनाम् अधिपतिरित्यधिपतिः तां रुद्रः अवेति असजते सः तिस्रः पुरः भित्त्वा येभ्यः लोकेभ्यः असुरान् प्रेति अनुदत यते उपसद इत्युपसदः उपसद्यन्त सज्जन्ते भ्रातृव्यपराणुत्या भ्रातृव्या अन्याम् आहुतिमित्याहुतिम् पुरस्तात् जुहुयाते यत् अन्याम् आहुतिमित्याहुतिम् पुरस्तात् जुहुजाते अन्यते मुखम् ध्रुवेण आघारमित्याघारम् येति
कारयति यज्ञस्य इति प्राज्ञात्रीपराङ्गे अधिक्रम्येत्यतिक्रम्य जुहोति पराजः एव येभ्यः लोकेभ्यः यजमानः भ्रातृव्यान् प्रेति नुदते पुनः याक्रम्येत्यति आक्रम्य उपसदमित्युपासदं जुहोति प्रणुद्येति येभ्यः लोकेभ्यः भ्रातृव्यान् जित्वा भ्रातृव्यलोकमिति भ्रातृव्यारोहतीत्यभि आरोहति देवाः वैयाः प्रातः उपसदयित्युपासदः उपासीदन्नित्युपासीदन् अन्नाताभिः असुरान् प्रेति याः सायं रात्र्यैताभिः यत् सायं प्रातरिति सायं प्रातः उपसद इत्युपासदः उपसद्यन्त इत्युपासद्यन्ते अहोरात्राभ्यामित्यः एव तत् यजमानः भ्रातृव्यान् प्रेति नुदते याः याज्याः स्युहोताः सायं पुरोणाख्या इति पुरः अनुवाक्याः कुर्यात् अजातयामत्वाजेत्ययातयामत्वाजातिस्रः उपसद इत्युपासदः उभेति यदि त्रयः इमे लोकाः इमान् एव लोकान् प्रीणाति षट् समिति पद्यन्ते षट् वै ऋतवः ऋतून् एव प्रीणाति द्वादशाहीने उपेति इति द्वादशमासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सर एव प्रीणाति चतुर्विंशतिरिति चतुर्विंशतिः समिति चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासा इत्यर्धमासाः अर्धमासानित्यर्धमासान् एव प्रीणाति आराग्रामित्याराग्राहम् अवान्तरदीक्षामित्यवान्तरदीक्षाम् उपेति याते यः कामयेत अस्मिन् मे लोके अर्धोगां स्यात् इति एकम् अग्रे अथ द्वौ अथ त्रीन् अथ चतुरः एषा वै अराग्रेत्यारा अग्रा अवान्तरदीक्षेत्यवान्तरदीक्षा अस्मिन् एव अस्मै लोके अर्धोगं भवति परोवरीयसीमिति परः वरीयसीमान्तरदीक्षामित्यवान्तरदीक्षाम् उपेति यः कामयेत अमुष्मिन् लोके अर्धगां स्यात् इति अथ द्वौ अथ एकं येषा वै परो वरीयसीति परः वरीयसी अवान्तरदीक्षेत्यवान्तरदीक्षा अमुष्मिन् एव अस्मै लोके अर्धगां भवति सुवर्गमिति सुभागम् लोकं यन्ति ये उपसदयित्युपासदा उपयन्ति इत्युपयन्ति तेषां यः नयत इत्युतो नयते हीयते एव सः न उदिति अनेषि इति नियम इव यः वै स्वार्थे तामिति स्वार्थां शान्तः हीयते उत सः निश्चाय सः वसति तस्मात् न अपरं उदिति नयेत दद्धा उदिति नयेत ॐ नमो भगवते वासुदेवाय कल्याणी कमले कान्ते कल्याणपुरनायिके कारुण्यकल्पलतिके పద్మావతి నమోస్తుతే. చాలా గొప్పదైనటువంటి శుభాన్ని తనను ఆశ్రయించినటువంటి భక్తులకు నిరంతరం అందించేటువంటి కళ్యాణి. కళ్యాణి అంటే శుభాన్ని కళ్యాణాన్ని అందించేటువంటి దివ్యమైన మూర్తి అని అర్థం. కాబట్టే మంత్రనాయికగా ఆయన యొక్క శక్తి ఆయన నుంచి ఆవిర్భవించి ఆయనకే ఆనందాన్ని ఇనుమడింపజేసిందని మాట పురాణంలో. కాబట్టే కళ్యాణపురనాయిక అని. తానున్నటువంటి సుఖపురం కళ్యాణపురం. అటువంటి కళ్యాణపురానికి నాయికగా ఉన్నటువంటి మూర్తి
కారుణ్య కల్పలత అని చెప్పబడుతోంది. అందుకనే కారుణ్య కల్పలతికాయై నమః అని. అదిగో అటువంటి తల్లి. वेदित्वमिति वेदित्वम् असुराणां वै इयम् अग्रे आसीत् यावत् आसीनः परापश्यतीति परापश्यति तावत् देवानां ते देवाः अब्रुवन् अस्तु एव नः अस्यापीति इति कियत् वः दास्यामः इति यावत् सलावृकीत्रिः परिक्रामतीति परिक्रामति तावत् नः दत्ता इति सः इन्द्रः सलावृकी रूपं कृत्वा इमां त्रिः सर्वतः परिति अक्रामत् तत् इमाम् अविन्दन्त यत् इमाम् अविन्दन्त तत् वेद्यै वेदित्वमिति वेदित्वम् संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपकल्प्तं क्लुप्तं श्रेयोऽवसीयायत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानागस्तपन्नभितपन् रोचनो रोचमानशोभनशोभमान कल्याणः
పంపినట్టివాడు చేరి ఇంటికి రాడటే ఇప్పుడింత విరహాన నేల పోరయేవే అలమేలు మంగవు అలమేలు మంగవు అలమేలు మంగవు నిన్నాంతడేమి ఎరగడా ఎలమిని ఎడకాతడు ఇచ్చకుడే
वै इयं सर्वा एव वेदीयति शिक्षामि इति तु वै अवमायेत् माया गजन्ते जगं प्रदेवतानि पश्चात् तिरश्ची भवति षट्त्रिकं सदिति षट् त्रिकं सत् प्राची चतुर्विकं सतिरिति चतुः विकं सतिः पुरस्तात् तिरश्ची दश दशेति दशा दशा समिति पच्यन्ते दशाक्षरेति दशाक्षरा विराडिति विराट् अन्नं विराडिति विराट् विराजेति विराजाः एव अन्नाज्यमित्यन्नाज्यम् अवेति रुन्धे उदिति हन्ति यत् एव अस्याः अमेध्यां तद् अवेति हन्ति उदिति हन्ति तस्मात् पुनः येति भवन्ति उत्तरमित्युत्तरं बर्हिषः उत्तरबर्हित्युत्तरा बर्हिः तृणाति प्रजा इति प्रजाः वै बर्हिः यजमानः उत्तरबर्हिरित्युत्तरा बर्हिः यजमानम् एव अयजमानात् उत्तरमित्युत्तरं करोति तस्मात् यजमानः अयजमानात् उत्तर इत्युत्तरः क्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणी एव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా
చెంత చిలుకలు కలకల పలుకా ప్రవల గెలుపు పావలు ముద్దు గులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ